वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रारम्भं कुर्मः। नारायण महोदय अस्ति वा? Maybe information you can tell about that 40 minutes. So the Zoom recording will end in 40 minutes. So I will restart the class again, okay? So when it is 35 minutes, I will leave the meeting. All of you please join again. So after 35 minutes, I'll restart the class. Then we can continue again, okay? So I think I'll get an information when it is just 10 minutes. At that time, I will stop the recording. Then we will all rejoin again. Narayanan Mahodaya, did you listen? Now what I said? Bhavan Shrutavan va? Mam Pichati va Mahodaya? No, Zoom recording. There is a little problem in the Zoom recording today. So what I will do is, we will continue the class for next 35 minutes. But after that, I will stop the recording. Then we have to rejoin again. Okay? You have to leave the meeting and again rejoin the meeting. Bhavatu. Sadhu. Okay, कोऽपि वक्तुं शक्नोति वा गतसप्ताहे वयं किं किं पठितवन्तः इति? वयं किं किं पठितवन्तः? नत्वस्य सूत्रत्रयम् अस्माभिः पठितम्। रसाभ्यां नोनः तस्य अर्थम् अनन्तरं अतः तस्मात् सूत्रात् के निमित्ताक्षराणि सन्ति इति अस्माभिः ज्ञातम्। अनन्तरं अट् कुप् वाङ्नुं व्यवायेपि इति सूत्रात् के व्यवधायक वर्णाः अव्यवधायक वर्णाः इति। अनन्तरं तृतीयसूत्रात् पूर्वपदात् संज्ञायाम् अघः इति सूत्रात् केवलं समस्तपदे तद् कथं भवति। किञ्चित् लाग् अस्ति महोदय, तत्र सम्यक् न शृणोमि। अस्तु, एकनिमिषम् अहं शेर् करोमि। अस्तु, रसाभ्यां नोनः इति सूत्रं वयं दृष्टवन्तः। तदनन्तरम् अट्कुप् वाङ्नुं व्यवायेपि, पूर्वपदात् संज्ञामगः, तदनन्तरम् एकं निषेधसूत्रं पदान्तस्य। 4 सूत्राणि वयं गतसप्ताहे पठितवन्तः। अद्य प्रातिपदिकान्त विभक्तिषु च तस्मिन् विषये पठिष्यामः। एतत् सूत्रमपि समासस्य सूत्रं। सामान्यतः समासे नत्वं न भवति, किन्तु केचनानि विशिष्टानि सूत्राणि सन्ति। गतसप्ताहे यथा वयं दृष्टवन्तः, पूर्वपदात् संज्ञामगः इति सूत्रेण समासे अपि नत्वं भवति। तादृशं प्रातिपदिकान्त नुं विभक्तिषु च इति सूत्रेण अपि समासे नत्वं भवति।
अत्र समासे कथं नत्वं भवति? पूर्वपदात् संज्ञाम् अगः इति सूत्रे वयं किं पठितवन्तः? तत्र पदद्वयमस्ति, स्मरति वा? पूर्वपदे किं भवति? यथा पूर्वपदे निमित्ताक्षराणि सन्ति, उत्तरपदे तद् नत्वस्य आदेशः भवितुम् अर्हति। सम्यक्। पूर्वपदे निमित्तवर्णः भवति, उत्तरपदे नत्वस्य कार्यं भवति। दन्तव्यनकारस्य स्थाने मूर्धन्यनकारस्य आदेशः भवति। एतस्मिन् सूत्रे अपि तथा एव। प्रथमम् अत्र त्रीणि कार्याणि सन्ति। प्रातिपदिकान्तनकारः इति एकं कार्यं, नुम् सम्बन्धनकारः इति एकं कार्यं, तदनन्तरं विभक्तिसम्बन्धी नकारः। अत्र माशवापिन् इति प्रातिपदिकान्तं स्वीकुर्मः। तत्र माशवापिन् इति अस्ति समस्तपदं। माश इति पूर्वपदं, वापिन् इति उत्तरपदं। वापिनौ, माशवापिनौ पूर्वं सम्पूर्णपदं भवति। तत्र माश इति पूर्वपदं, वापिनौ इति उत्तरपदं। वापिनौ, सो पूर्वपदे निमित्तवर्णः शकारः अस्ति। माशः इति पदस्य प्रातिपदिकं माश। सो माश अत्र अस्ति, अत्र निमित्तवर्णः अस्ति। वापिनौ इति उत्तरपदं, तत्र एव नत्वं भवति। तत्र एतस्मिन् सूत्रे किं वदति? उत्तरपदे नत्वम् अत्र त्रीणि स्थलेषु भवति, 3 स्थलेषु भवति। प्रथमस्थलं प्रातिपदिकान्तनकारः इत्युक्ते प्रातिपदिकस्य अन्ते। वापिनौ इति पदे वापिन् इति प्रातिपदिकम्, औ इति सुप्रत्यय। अत्र वापिन् नकारः अन्ते अस्ति, प्रातिपदिकं वापिन्, तस्य अन्ते नकारः अस्ति, अतः तत्र एव नत्वं भवति। एतस्मिन् सूत्रे रूपद्वयं भवति, विकल्पेन अत्र नत्वं भवति। नत्वरहितरूपम् एकं रूपं, नत्वसहितरूपम् एकं रूपं। माशवापिनौ, माशवापिणौ इति रूपद्वयं भवति। कुत्र नत्वं भवति? प्रातिपदिकस्य अन्ते नकारः अस्ति चेत् तस्मिन् स्थले, तस्मिन् स्थाने मूर्धन्यनकारः आदेशः भवति। माशवापिन् इति प्रातिपदिकं, तत्र नकारः अन्ते अस्ति। पूर्वपदं माश, उत्तरपदं वापिन्। तत्र माश इति पूर्वपदे शकारः अस्ति, निमित्तवर्णः अस्ति। वापिन् इति उत्तरपदे किं भवति? प्रातिपदिकस्य अन्ते नकारः अस्ति, तत्र एव मूर्धन्यनकारः आदेशः भवति। अतः माशवापिनौ, अत्र औ इति प्रथमा विभक्ति द्विवचनं, पुल्लिङ्गे प्रथमा विभक्ति द्विवचनं, तदपि योजयामः। तदनन्तरं किं भवति? माशवापिनौ इति भवति, माशवापिणौ इत्यपि भवति। रूपद्वयमपि साधु। तदनन्तरं द्वितीयविषयः नुम् सम्बन्धनकारः। नुम् सम्बन्धनकारः इत्युक्ते नकारस्य आगमः। नुम् इत्युक्ते नकारस्य आगमः। अत्र अट्कुप् वाङ्नुम् व्यवायेति, तस्मिन् सूत्रे नुम् इत्युक्ते अनुस्वारः, तत्र नकारस्य आगमः नास्ति। किन्तु एतस्मिन् सूत्रे नुम् इत्युक्ते नकारस्य आगमः। तत्र नकारस्य आगमः कुत्र भवति? नपुंसकलिङ्गस्य
बहुवचने प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने प्रत्यये नुम् भवति नकारस्य आगमः भवति उदाहरणार्थं फलशब्द अत्र किं भवति प्रथमा विभक्ति बहुवचने फलानि द्वितीया विभक्ति बहुवचने फलानि इति भवति तादृशमेव पुष्पाणि वस्त्राणि तत्र सर्वत्र प्रथमा विभक्ति बहुवचने आनि आनि इति श्रूयते किमर्थं श्रूयते नकारस्य आगमनेन तत्र प्रत्यये नकारस्य आगमः भवति अतः नुम् सम्बन्ध नकारः इति किं सूचयति नपुंसकलिङ्गे प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने तयोः प्रत्ययेषु किं भवति नुम् नकारस्य आगमः भवति अतः तत्रापि नत्वं भवति उदाहरणं पश्यामः माषवाप इति प्रातिपदिकं नपुंसकलिङ्ग प्रातिपदिकं पुल्लिङ्गे माषवापिन् इति प्रातिपदिकं नपुंसकलिङ्गे माषवाप इति प्रातिपदिकं यथा फल तादृशं माषवाप तत्र किं भवति माषवापानि इति पदं तत्र माष इति पूर्वपदं वापानि इति उत्तरपदं पूर्वपदे शकारः अस्ति निमित्तवर्णः अस्ति तत्र उत्तरपदे आनि इति श्रूयते तत्र एव नकारस्य आगमः अस्ति अतः माष योगः वापा योगः इन् तत्र एव नकारस्य आगमः भवति तदनन्तरम् इ भवति अतः माषवापाणि माषवापानि इति रूपद्वयं भवति नपुंसकलिङ्गे प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने तदनन्तरं विभक्ति सम्बन्धी नकारः वयं जानीमः नत्वं कुत्र कुत्र विभक्तिषु भवति रामः इति शब्दं स्वीकुर्मः चेत् कुत्र कुत्र नत्वं भवति विभक्तिषु रामान् इति पदान्ते नकारः न पदान्ते नकारः न विभक्तिरूपं पदान्तस्य नकारस्य विषये न तत्र नत्वं न भवति खलु कुत्र नत्वं कुत्र भवति रामेण सम्यक् तदनन्तरं रामाणां सम्यक् अतः तृतीया विभक्ति एकवचने भवति षष्ठी विभक्ति बहुवचने अपि भवति पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति तस्मिन् विषये एव तृतीयनियमः अस्ति विभक्तिसम्बन्धी नकारः इत्युक्ते तत्र डाङ् सिङ् सामि नात्स्या इति सूत्रेण पुल्लिङ्गे नपुंसकलिङ्गे तृतीया विभक्ति एकवचने इन इति आदेशः भवति ता इति सुप्रत्यय तृतीया विभक्ति एकवचने सुप्रत्यय किं ता तस्य आदेशः भवति इन इति आदेशः भवति तत्र एव नकारः अस्ति अतः माषवापेण इति रूपद्वयम् अस्ति माषवापेन एकं रूपं माषवापेण तत्र नत्वं न भवति द्वितीयपदे नत्वं भवति तादृशमेव प्रातिपदिकान्तनकारे अपि प्रथमपदे नत्वं न भवति द्वितीयपदे नत्वं भवति अतः एव वापिन् इति अस्ति अतः वापिनौ नत्वं भूत्वा किं भवति वापिनौ इति भवति तादृशमेव नुम् सम्बन्धनकारे अपि माषवापाणि माषवापाणि तत्र नकारस्य आगमः अस्ति तस्य स्थाने एव नत्वं भवति विभक्तिसम्बन्धी नकारे किं भवति ता इति तृतीया विभक्ति एकवचन सुप्रत्यय ता किन्तु तत्र इन इति आदेशः भवति कथम् इन इति आदेशः भवति इत्युक्ते एतस्मिन् सूत्रेण ताङ् सिङ् सामि नात्स्याः इति सूत्रेण तत्र इन इति आदेशः भवति अतः माषवापेन प्रथमपदे नत्वं न भवति द्वितीयपदे
नत्वं भवति। अतः एतस्मिन् सूत्रे नत्वं विकल्पेन भवति। पूर्वं वयं 4 सूत्राणि पठितवन्तः, 3 सूत्राणि एव नत्वं भवति। तत्र सर्वत्र नत्वं नित्यं भवति, विकल्पेन न। किन्तु एतस्मिन् सूत्रे नत्वं विकल्पेन भवति, अतः रूपद्वयं भवति। यथा सौकर्यं भवत्याः सौकर्यं मम प्रश्नः वर्तते। अतः अत्र अट्कुप्वाङ्नुं व्यवायेपि इति द्वितीयसूत्रात् तत्र नुम् इति उपसर्गः न अनुस्वारः किल? आम्, सत्यं। तस्मात् णत्वस्य आदेशः भवति एव किल? भवति तत्र तत् अनुस्वारं यथा आगच्छति तत्र निश्चयेन णत्वस्य आदेशः भवति एव किल? ब्रह्म इति ब्रह्मणं न तादृशं पदमपि उदाहरणमपि भवती स्थापितवती तत्र स्लैड् मध्ये। इत्युक्ते अनुस्वारस्य तत्र नुम् इत्युक्ते तत्र णत्वस्य आदेशः भवति एव किल तत्र तस्मात् सूत्रात्? तत्र नकारस्य आदेशः भवति इत्युक्ते अत्र ब्रह्मणं तत्र नकारस्य स्थाने णकारः आदेशः भवति। अत्र विकल्पेन भवति तादृशं वा? कस्मिन् सूत्रे विकल्पेन भवति? अट्कुप्वाङ्नुं व्यवायेति अस्मिन् स्लैड् मध्ये एकस्मिन् सूत्रे विकल्पेन नत्वं भवति, किन्तु रसाभ्यां नोणः समानपदे तत्र नत्वं नित्यं भवति, विकल्पेन न। अट्कुप्वाङ्नुं व्यवायेति तस्मिन् सूत्रे अपि नत्वं नित्यं भवति, विकल्पेन न। पूर्वपदात् संज्ञामगः तस्मिन् सूत्रे अपि नत्वं नित्यं भवति, विकल्पेन न। किन्तु एतस्मिन् सूत्रे नत्वं विकल्पेन भवति, अतः रूपद्वयं भवति। स्पष्टं वा? अस्तु। रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नुं व्यवायेति इति सूत्रं समानपदे भवति, अतः तत्र निश्चयेन नत्वं नित्यं भवति। तदनन्तरं पूर्वपदात् संज्ञामगः यद्यपि तत्र समस्त पदस्य सूत्रम् एव, तदापि तत्रापि नत्वं नित्यं भवति। केवलम् एतस्मिन् सूत्रे विकल्पेन नत्वं भवति। अतः एतस्मिन् सूत्रे किं भवति? समस्तपदसूत्रम्, अतः पूर्वपदम् उत्तरपदम् इति भवति। प्रथमः उदाहरणे माशवापिनौ इति सम्पूर्णपदे माश इति पूर्वपदं, वापिनौ इति उत्तरपदं। पूर्वपदे निमित्तवर्णः अस्ति वा? माश तत्र शकारः निमित्तवर्णः, अतः अस्ति। वापिनौ तत्र किं भवति? तत्र वापिन् इति प्रातिपदिकं भवति, औ इति सुप्रत्ययः भवति। अतः प्रातिपदिकस्य अन्ते नकारः अस्ति वा इति द्रष्टव्यम्। अस्ति चेत् तत्र नत्वं भवति विकल्पेन। अस्तु। तदनन्तरं किं भवति? नुं सम्बद्ध नकारः। तत्र नपुंसकलिङ्गविषये प्रथमा विभक्ति बहुवचने, द्वितीया विभक्ति बहुवचने प्रत्यये किं भवति? सुप्रत्यये नकारस्य आगमः भवति। अतः एव तत्र माशवापानि माशवापानि इति अस्ति, तत्र नकारस्य आगमः। नुम् इत्युक्ते नकारस्य आगमः। माशा इति पूर्वपदं, तत्र शकारः निमित्तवर्णः अस्ति। उत्तरपदे नकारस्य आगमः अस्ति,
अतः तत्र अपि नत्वं विकल्पेन भवति। तदनन्तरं विभक्तिसम्बन्धी नकारः इत्युक्ते पुल्लिङ्ग नपुंसकलिङ्गे तृतीया विभक्ति एकवचने भवति, षष्ठी बहुवचने भवति। तत्रापि टा इति तृतीया विभक्ति, अत्र अहं केवलं तृतीया विभक्ति विषये एव दर्शयामि, षष्ठी विभक्ति अहं न दर्शितवती। केवलं तृतीया विभक्ति तत्र कथं भवति रूपम् इत्येव तत्र अस्ति। अत्र टा इति सुप्रत्ययः, तृतीया विभक्ति एकवचने टा इति प्रत्ययः अस्ति। तस्य स्थाने इन इति आदेशः भवति। अतः माशवापेन माशवापेण अत्र किं भवति? अत्र गुणसन्धि भवति। वाप योगः इन, अ योगः इ किं भवति? तत्र ये इति गुणसन्धि, अतः एव माशवापेन इति अस्ति। तत्रापि माश इति पूर्वपदं, वापेन इति उत्तरपदं। पूर्वपदे शकारः अस्ति, उत्तरपदे नकारः अस्ति। आदेशः इन इति, तत्र आदेशे एव नकारः अस्ति, तस्मिन् स्थाने नत्वं भवति। अतः रूपद्वयम् अस्ति। एतस्मिन् सूत्रे नत्वं विकल्पेन भवति। In another 2 minutes I will log out, then I will log in again. Okay? माशवाप इत्युक्ते नेक्स्ट् स्लैड् अहं दर्शयामि, तत्र अस्ति। थैंक यू मा। सो नत्वम् इति प्रातिपदिकस्य अन्ते नकारः अस्ति चेत् भवति। नकारस्य आगमः नपुंसकलिङ्गे प्रथमा विभक्ति बहुवचने, द्वितीया विभक्ति बहुवचने भवति। तदनन्तरं विभक्तिषु तृतीया विभक्ति एकवचने, षष्ठी तत्र बहुवचने, षष्ठी बहुवचने अपि भवति। अस्तु, पुनः वयं सर्वे आगच्छामः। अस्तु।